ओम श्री गणेशाय नमः। अथ श्री सीताराम स्तोत्र। अयोध्यापुर नेतारं मिथिलापुर नायिकां राघवाणामलंकारं वैदेहानामलंक्रियां रघूणां कुलदीपं च निमीनां कुलदीपिकां सूर्यवंश समुद्भूतं सोमवंश समुद्भवां पुत्रं दशरथस्याद्यं पुत्रीं जनक भूपतेः वसिष्ठानुमताचारं शतानन्दमतानुगां कौसल्यागर्भसम्भूतं वेदिगर्भोदितां स्वयं पुण्डरीकविशालाक्ष्यं स्फुरदिन्देवरेक्षणां चन्द्रकान्ताननाम्भोजं चन्द्रबिम्बोपमाननां मत्तमातङ्गगमनं मत्तहंसवधूगतां चन्द्रनार्दभुजामध्यं कुम्कुमार्द्रकुचस्थलीं चापलङ्कृतहस्ताब्जं पदमालङ्कृतपाणिकां शरणागतगोप्तारं प्रणिपादप्रसादिकां कालमेघनिभं रामं कार्तस्वरसमप्रभां दिव्यसिंहासनासीनं दिव्यस्रवस्त्रभूषणाम् अनुक्षणं कटाक्षाभ्याम् अन्योन्येक्षणकाङ्क्षिणौ अन्योन्यसदृशाकारौ त्रैलोक्यगृहदम्पती इमौ युवां प्रणम्याहं भजाम्यद्य कृतार्थताम् अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्यास् सम्पदः सकलार्थदाः। एवं श्रीरामचन्द्रस्य जानक्याश्च विशेषतः कृतं हनुमता पुण्यं स्तोत्रं सद्यो विमुक्तिदं यः पठेत् प्रातरुत्थाय सर्वान् कामान् वाप्नुयात्। श्री आञ्जनेय स्तोत्र। ओम आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमंत्र निराकर्ता परयंत्र प्रभेदकः सर्वग्रह विनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्व लोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्बालसन्नद्ध लम्बमानः शिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः काराग्निविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरिसुतः सीताशोकनिवारकः अंजनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणीभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः
शूरो दैत्यकुलान्तकः सुरार्चितो महातेज रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमेनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महारावणमर्दनः स्फटिकाभो वागधीशो नव्यविकृतपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमि प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनारकः पार्थध्वजाग्रसंवासी शरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत् प्रीतिवर्धनः सीतासमेत श्रीराम भद्रपूजाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं यः पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। श्रीहनुमध्यानस्तोत्रम्। नमस्ते देवदेवेश नमस्ते राक्षसान्तक नमस्ते वानराधीश नमस्ते वायुनन्दन नमस्त्रिमूर्तिर्वपुषे वेदवेद्याय ते नमः रेवानदीविहाराय सहस्रभुजधारिणे सहस्रवनितालोल कपिरूपाय ते नमः दशाननवधार्थाय पञ्चाननधराय च सुवरचलाकतत्राय तस्मै हनुमते नमः करकटीवधवेलायां षडाननधराय च सर्वलोकहितार्थाय वायुपुत्राय ते नमः रामाङ्कमुद्राधराय ब्रह्मलोकनिवासिने विंशद्भुजसमेताय तस्मै रुद्रात्मने नमः सर्वस्वतन्त्रदेवाय नानायुधधराय च दिव्यमङ्गलरूपाय हनुमद्ब्रह्मणे नमः दुर्दण्डिबन्धमोक्षाय कालनेमिहराय च मैरावणविनाशाय वज्रदेहाय ते नमः सर्वलोकप्रपूर्णाय भक्तानां हृन्नव्यासिने आर्तानां रक्षणार्थाय वेदवेद्याय ते नमः सर्वमन्त्रस्वरूपाय सृष्टिस्थित्यन्तहेतवे नानावर्णधरायास्तु पापनाशयते नमः गङ्गातीरे विप्रमुख कपिलानुग्रहच्छया चतुर्भुजावताराय भविष्यद्ब्रह्मणे नमः कौपीनकटिसूत्राय दिव्ययज्ञोपवीतिने पीताम्बरधरायास्तु कालरूपाय ते नमः यज्ञकर्त्रे यज्ञभोक्त्रे नानाविद्याविहारिणे त्रिमूर्तितेजो वपुषे दिव्यरूपाय ते नमः कदलीफलहस्ताय हेमरम्बाविहारिणे भक्तध्यानवसन्ताय सर्वभूतात्मने नमः वल्लरीधार्ययुक्ताय सहस्राश्वरथाय च गुण्डक्रियागीतगान चतुराय नमो नमः पञ्चाशद्व्रणरूपाय सूक्ष्मरूपाय विष्णवे नरवानरवेषाय बहुरूपाय ते नमः लङ्किणीवशवेलायामष्टादशभुजात्मने ध्वजदत्तप्रपन्नाय अग्निगर्भाय ते नमः उष्ट्रारोहविराराय पार्वतीनन्दनाय च वज्रप्रहारचिह्नाय तस्मै सर्वात्मने नमः पम्पातीरविहाराय केसरीनन्दनाय च तप्तकाञ्चनवर्णाय वीररूपाय ते नमः शक्तिं पाशं च कुन्तं परशमपि हलं तोमरं खेटकं च
शङ्खं चक्रं त्रिशूलं मुसलमपि गदां पट्टसमुद्गरं च गाण्डीवं चारुपद्मं द्विनवभुजवरे खड्गमय्या ददानं वन्देऽहं वायुसूनुं सुररिपुमथनं भक्तरक्षाधुरीणीम् अयोध्यापुरनेतारं मिथिलापुरनायिकां राघवाणामलङ्कारं वैदेहानामलङ्क्रियां रघूणां कुलदीपं च निमीनां कुलदीपिकां सूर्यवंशसमुद्भूतं सोमवंशसमुद्भवां पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः वसिष्ठानुमताचारं शतानन्दमतानुगां कौसल्यागर्भसम्भूतं वेदिगर्भोदितां स्वयं पुण्डरीकविशालाक्षं स्फुरदिन्देवरेक्षणां चन्द्रकान्ताननाम्भोजं चन्द्रबिम्बोपमाननां मत्तमातङ्गगमनं मत्तहंसवधूगतां चन्द्रनार्दभुजामध्यं कुम्कुमार्द्रकुचस्थलीं चापलङ्कृतहस्ताब्जं पदमालङ्कृतपाणिकां शरणागतगोप्तारं प्रणिपादप्रसादिकां कालमेघनिभं रामं कार्तस्वरसमप्रभां दिव्यसिंहासनासीनं दिव्यस्रवस्त्रभूषणाम् अनुक्षणं कटाक्षाभ्याम् अन्योन्येक्षणकाङ्क्षिणौ अन्योन्यसदृशाकारौ त्रैलोक्यगृहदम्पती इमौ युवां प्रणम्याहं भजाम्यद्य कृतार्थताम् अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्यास् सम्पदः सकलार्थदाः एवं श्रीरामचन्द्रस्य जानक्याश्च विशेषतः कृतं हनुमता पुण्यं स्तोत्रं सद्यो विमुक्तिदं यः पठेत् प्रातरुत्थाय सर्वान् कामान् वाप्नुयात्। श्री आञ्जनेय स्तोत्रम्। ॐ आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेनसहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्बालसन्नद्ध लम्बमानः शिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः काराग्निविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरिसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणीभञ्जनः श्रीमान्
सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमेनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महारावणमर्दनः स्फटिकाभो वागधीशो नव्यविकृतपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमि प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदापहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनारकः पार्थध्वजाग्रसंवासी शरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत् प्रीतिवर्धनः सीतासमेत श्रीराम भद्रपूजाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतम् यः पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। श्रीहनुमध्यानस्तोत्रम्। नमस्ते देवदेवेश नमस्ते राक्षसान्तक नमस्ते वानराधीश नमस्ते वायुनन्दन नमस्त्रिमूर्तिर्वपुषे वेदवेद्याय ते नमः। रेवानदीविहाराय सहस्रभुजधारिणे सहस्रवनितालोल कपिरूपाय ते नमः। दशाननवधार्थाय पञ्चाननधराय च सुवरचलाकतत्राय तस्मै हनुमते नमः। करकटीवधवेलायां षडाननधराय च सर्वलोकहितार्थाय वायुपुत्राय ते नमः। रामाङ्कमुद्राधराय ब्रह्मलोकनिवासिने विंशद्भुजसमेताय तस्मै रुद्रात्मने नमः। सर्वस्वतन्त्रदेवाय नानायुधधराय च दिव्यमङ्गलरूपाय हनुमद्ब्रह्मणे नमः। दुर्दण्डिबन्धमोक्षाय कालनेमिहराय च मैरावणविनाशाय वज्रदेहाय ते नमः। सर्वलोकप्रपूर्णाय भक्तानां हृन्नव्यासिने आर्तानां रक्षणार्थाय वेदवेद्याय ते नमः। सर्वमन्त्रस्वरूपाय सृष्टिस्थित्यन्तहेतवे नानावर्णधरायास्तु पापनाशयते नमः। गङ्गातीरे विप्रमुख कपिलानुग्रहच्छया चतुर्भुजावताराय भविष्यद्ब्रह्मणे नमः। कौपीनकटिसूत्राय दिव्ययज्ञोपवीतिने पीताम्बरधरायास्तु कालरूपाय ते नमः। यज्ञकर्त्रे यज्ञभोक्त्रे नानाविद्याविहारिणे त्रिमूर्तितेजो वपुषे दिव्यरूपाय ते नमः। कदलीफलहस्ताय हेमरम्बाविहारिणे भक्तध्यानवसन्ताय सर्वभूतात्मने नमः। वल्लरीधार्ययुक्ताय सहस्राश्वरथाय च गुण्डक्रियागीतगान चतुराय नमो नमः। पञ्चाशद्वर्णरूपाय सूक्ष्मरूपाय विष्णवे नरवानरवेषाय बहुरूपाय ते नमः। लङ्किणीवशवेलाय अष्टादशभुजात्मने ध्वजदत्तप्रपन्नाय अग्निगर्भाय ते नमः। उष्ट्रारोहविराराय पार्वतीनन्दनाय च वज्रप्रहारचिह्नाय तस्मै सर्वात्मने नमः। पम्पातीरविहाराय केसरीनन्दनाय च तप्तकाञ्चनवर्णाय
वीररूपाय ते नमः। शक्तिं पाशं च कुन्तं परशमपि हलं तोमरं खेटकं च शङ्खं चक्रं त्रिशूलं मुसलमपि गदां पट्टसमुद्गरं च गाण्डीवं चारुपद्मं द्विनवभुजवरे खड्गमय्या ददानं वन्देऽहं वायुसूनुं सुररिपुमथनं भक्तरक्षाधुरीणीम्। अयोध्यापुरनेतारं मिथिलापुरनायिकां राघवाणामलङ्कारं वैदेहानामलङ्क्रियां रघूणां कुलदीपं च निमीनां कुलदीपिकां सूर्यवंशसमुद्भूतं सोमवंशसमुद्भवां पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः वसिष्ठानुमताचारं शतानन्दमतानुगां कौसल्यागर्भसम्भूतं वेदिगर्भोदितां स्वयं पुण्डरीकविशालाक्ष्यं स्फुरदिन्देवरेक्षणां चन्द्रकान्ताननाम्भोजं चन्द्रबिम्बोपमाननां मत्तमातङ्गगमनं मत्तहंसवधूगतां चन्द्रनार्दभुजामध्यं कुङ्कुमार्द्रकुचस्थलीं चापलङ्कृतहस्ताब्जं पदमालङ्कृतपाणिकां शरणागतगोप्तारं प्रणिपादप्रसादिकां कालमेघनिभं रामं कार्तस्वरसमप्रभां दिव्यसिंहासनासीनं दिव्यस्रवस्त्रभूषणाम् अनुक्षणं कटाक्षाभ्याम् अन्योन्येक्षणकाङ्क्षिणौ अन्योन्यसदृशाकारौ त्रैलोक्यगृहदम्पती इमौ युवां प्रणम्याहं भजाम्यद्य कृतार्थताम्। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्यास् सम्पदः सकलार्थदाः। एवं श्रीरामचन्द्रस्य जानक्याश्च विशेषतः कृतं हनुमता पुण्यं स्तोत्रं सद्यो विमुक्तिदं यः पठेत् प्रातरुत्थाय सर्वान् कामान् वाप्नुयात्। श्री आञ्जनेय स्तोत्रम्। ॐ आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेनः सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्बालसन्नद्ध लम्बमानः शिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः काराग्निविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरिसुतः सीताशोकनिवारकः अंजनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो
दैत्यकार्यविघातकः अक्ष्यहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणी भञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमेनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महारावणमर्दनः स्फटिकाभो वागधीशो नव्यविकृतपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमि प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनारकः पार्थध्वजाग्रसंवासी शरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम भद्रपूजाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं यः पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। श्रीहनुमध्यानस्तोत्रम्। नमस्ते देवदेवेश नमस्ते राक्षसान्तक नमस्ते वानराधीश नमस्ते वायुनन्दन नमस्त्रिमूर्तिर्वपुषे वेदवेद्याय ते नमः रेवानदीविहाराय सहस्रभुजधारिणे सहस्रवनितालोल कपिरूपाय ते नमः दशाननवधार्थाय पञ्चाननधराय च सुवरचलाकतत्राय तस्मै हनुमते नमः करकटीवधवेलायां षडाननधराय च सर्वलोकहितार्थाय वायुपुत्राय ते नमः रामाङ्कमुद्राधराय ब्रह्मलोकनिवासिने विंशद्भुजसमेताय तस्मै रुद्रात्मने नमः सर्वस्वतन्त्रदेवाय नानायुधधराय च दिव्यमङ्गलरूपाय हनुमद्ब्रह्मणे नमः दुर्दण्डिबन्धमोक्षाय कालनेमिहराय च मैरावणविनाशाय वज्रदेहाय ते नमः सर्वलोकप्रपूर्णाय भक्तानां हृन्नव्यासिने आर्तानां रक्षणार्थाय वेदवेद्याय ते नमः सर्वमन्त्रस्वरूपाय सृष्टिस्थित्यन्तहेतवे नानावर्णधरायास्तु पापनाशयते नमः गङ्गातीरे विप्रमुख कपिलानुग्रहच्छया चतुर्भुजावताराय भविष्यद्ब्रह्मणे नमः कौपीनकटिसूत्राय दिव्ययज्ञोपवीतिने पीताम्बरधरायास्तु कालरूपाय ते नमः यज्ञकर्त्रे यज्ञभोक्त्रे नानाविद्याविहारिणे त्रिमूर्तितेजो वपुषे दिव्यरूपाय ते नमः कदलीफलहस्ताय हेमरम्बाविहारिणे भक्तध्यानवसन्ताय सर्वभूतात्मने नमः वल्लरीधार्ययुक्ताय सहस्राश्वरथाय च गुण्डक्रियागीतगान चतुराय नमो नमः पञ्चाशद्व्रणरूपाय सूक्ष्मरूपाय विष्णवे नरवानरवेषाय बहुरूपाय ते नमः लङ्किणीवशवेलायामष्टादशभुजात्मने ध्वजदत्तप्रपन्नाय अग्निगर्भाय ते नमः उष्ट्रारोहविराराय पार्वतीनन्दनाय च वज्रप्रहारचिह्नाय
तस्मै सर्वात्मने नमः। पंपातीरविहाराय केसरी नंदनाय च तप्तकाञ्चनवर्णाय वीररूपाय ते नमः। शक्तिं पाशं च कुन्तं परशमपि हलं तोमरं खेटकं च शङ्खं चक्रं त्रिशूलं मुसलमपि गदां पट्टसमुद्गरं च गाण्डीवं चारुपद्मं द्विनवभुजवरे खड्गमय्या ददानं वन्देऽहं वायुसूनुं सुररिपुमथनं भक्तरक्षाधुरीणीम्। अयोध्यापुरनेतारं मिथिलापुरनायिकां राघवाणामलङ्कारं वैदेहानामलङ्क्रियां रघूणां कुलदीपं च निमीनां कुलदीपिकां सूर्यवंशसमुद्भूतं सोमवंशसमुद्भवां पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः वसिष्ठानुमताचारं शतानन्दमतानुगां कौसल्यागर्भसम्भूतं वेदिगर्भोदितां स्वयं पुण्डरीकविशालाक्ष्यं स्फुरदिन्देवरेक्षणां चन्द्रकान्ताननाम्भोजं चन्द्रबिम्बोपमाननां मत्तमातङ्गगमनं मत्तहंसवधूगतां चन्द्रनार्दभुजामध्यं कुम्कुमार्द्रकुचस्थलीं चापलङ्कृतहस्ताब्जं पदमालङ्कृतपाणिकां शरणागतगोप्तारं प्रणिपादप्रसादिकां कालमेघनिभं रामं कार्तस्वरसमप्रभां दिव्यसिंहासनासीनं दिव्यस्रवस्त्रभूषणाम् अनुक्षणं कटाक्षाभ्याम् अन्योन्येक्षणकाङ्क्षिणौ अन्योन्यसदृशाकारौ त्रैलोक्यगृहदम्पती इमौ युवां प्रणम्याहं भजाम्यद्य कृतार्थताम्। अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्यास् सम्पदः सकलार्थदाः। एवं श्रीरामचन्द्रस्य जानक्याश्च विशेषतः कृतं हनुमता पुण्यं स्तोत्रं सद्यो विमुक्तिदं यः पठेत् प्रातरुत्थाय सर्वान् कामान् वाप्नुयात्। श्री आञ्जनेय स्तोत्रम्। ओम आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमंत्र निराकर्ता परयंत्र प्रभेदकः सर्वग्रह विनाशी च भीमसेन सहायकृत सर्वदुःखहरः सर्व लोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्व विद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्बालसन्नद्ध लम्बमानः शिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः काराग्निविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् वानरः केसरिसुतः सीताशोकनिवारकः अञ्जनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो
दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणीभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमेनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महारावणमर्दनः स्फटिकाभो वागधीशो नव्यविकृतपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमि प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदापहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनारकः पार्थध्वजाग्रसंवासी शरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत् प्रीतिवर्धनः सीतासमेत श्रीराम भद्रपूजाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतम् यः पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। श्रीहनुमध्यानस्तोत्रम्। नमस्ते देवदेवेश नमस्ते राक्षसान्तक नमस्ते वानराधीश नमस्ते वायुनन्दन नमस्त्रिमूर्तिर्वपुषे वेदवेद्याय ते नमः। रेवानदीविहाराय सहस्रभुजधारिणे सहस्रवनितालोल कपिरूपाय ते नमः। दशाननवधार्थाय पञ्चाननधराय च सुवरचलाकतत्राय तस्मै हनुमते नमः। करकटीवधवेलायां षडाननधराय च सर्वलोकहितार्थाय वायुपुत्राय ते नमः। रामाङ्कमुद्राधराय ब्रह्मलोकनिवासिने विंशद्भुजसमेताय तस्मै रुद्रात्मने नमः। सर्वस्वतन्त्रदेवाय नानायुधधराय च दिव्यमङ्गलरूपाय हनुमद्ब्रह्मणे नमः। दुर्दण्डिबन्धमोक्षाय कालनेमिहराय च मैरावणविनाशाय वज्रदेहाय ते नमः। सर्वलोकप्रपूर्णाय भक्तानां हृन्नव्यासिने आर्तानां रक्षणार्थाय वेदवेद्याय ते नमः। सर्वमन्त्रस्वरूपाय सृष्टिस्थित्यन्तहेतवे नानावर्णधरायास्तु पापनाशयते नमः। गङ्गातीरे विप्रमुख कपिलानुग्रहच्छया चतुर्भुजावताराय भविष्यद्ब्रह्मणे नमः। कौपीनकटिसूत्राय दिव्ययज्ञोपवीतिने पीताम्बरधरायास्तु कालरूपाय ते नमः। यज्ञकर्त्रे यज्ञभोक्त्रे नानाविद्याविहारिणे त्रिमूर्तितेजो वपुषे दिव्यरूपाय ते नमः। कदलीफलहस्ताय हेमरम्बाविहारिणे भक्तध्यानवसन्ताय सर्वभूतात्मने नमः। वल्लरीधार्ययुक्ताय सहस्राश्वरथाय च गुण्डक्रियागीतगान चतुराय नमो नमः। पञ्चाशद्वर्णरूपाय सूक्ष्मरूपाय विष्णवे नरवानरवेषाय बहुरूपाय ते नमः। लङ्किणीवशवेलाय
अष्टादशभुजात्मने ध्वजदत्त प्रपन्नाय अग्निगर्भाय ते नमः उष्ट्रारोह विराराय पार्वती नंदनाय च वज्रप्रहार चिह्नाय तस्मै सर्वात्मने नमः पंपातीरविहाराय केसरी नंदनाय च तप्तकाञ्चनवर्णाय वीररूपाय ते नमः शक्तिं पाशं च कुन्तं परशमपि हलं तोमरं खेटकं च शङ्खं चक्रं त्रिशूलं मुसलमपि गदां पट्टसमुद्गरं च गाण्डीवं चारुपद्मं द्विनवभुजवरे खड्गमय्या ददानं वन्देऽहं वायुसूनुं सुररिपुमथनं भक्तरक्षाधुरीणीम् अयोध्यापुरनेतारं मिथिलापुरनायिकां राघवाणामलङ्कारं वैदेहानामलङ्क्रियां रघूणां कुलदीपं च निमीनां कुलदीपिकां सूर्यवंशसमुद्भूतं सोमवंशसमुद्भवां पुत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः वसिष्ठानुमताचारं शतानन्दमतानुगां कौसल्यागर्भसम्भूतं वेदिगर्भोदितां स्वयं पुण्डरीकविशालाक्ष्यं स्फुरदिन्देवरेक्षणां चन्द्रकान्ताननाम्भोजं चन्द्रबिम्बोपमाननां मत्तमातङ्गगमनं मत्तहंसवधूगतां चन्द्रनार्दभुजामध्यं कुङ्कुमार्द्रकुचस्थलीं चापलङ्कृतहस्ताब्जं पदमालङ्कृतपाणिकां शरणागतगोप्तारं प्रणिपादप्रसादिकां कालमेघनिभं रामं कार्तस्वरसमप्रभां दिव्यसिंहासनासीनं दिव्यस्रवस्त्रभूषणाम् अनुक्षणं कटाक्षाभ्याम् अन्योन्येक्षणकाङ्क्षिणौ अन्योन्यसदृशाकारौ त्रैलोक्यगृहदम्पती इमौ युवां प्रणम्याहं भजाम्यद्य कृतार्थताम् अनेन स्तौति यः स्तुत्यं रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्यास् सम्पदः सकलार्थदाः एवं श्रीरामचन्द्रस्य जानक्याश्च विशेषतः कृतं हनुमता पुण्यं स्तोत्रं सद्यो विमुक्तिदं यः पठेत् प्रातरुत्थाय सर्वान् कामान् वाप्नुयात्। श्री आञ्जनेय स्तोत्रम्। ॐ आञ्जनेयो महावीरो हनुमान् मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवी मुद्राप्रदायकः अशोकवनिकाच्छेत्ता सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेनः सहायकृत सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमूलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुः बलसिद्धिकरः सर्वविद्यासम्पत्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुराननः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्बालसन्नद्ध लम्बमानः शिखोज्ज्वलः गन्धर्वविद्यातत्त्वज्ञो महाबलपराक्रमः काराग्निविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान्
वानरः केसरिसुतः सीताशोकनिवारकः अंजनागर्भसम्भूतो बालार्कसदृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षयहन्ता काञ्चनाभः पञ्चवक्त्रो महातपाः लङ्किणीभञ्जनः श्रीमान् सिंहिका प्राणभञ्जनः गन्धमादनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरः शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमेनाकपूजितः कबलीकृतमार्तण्ड मण्डलो विजितेन्द्रियः रामसुग्रीवसन्धाता महारावणमर्दनः स्फटिकाभो वागधीशो नव्यविकृतपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्ता शुचिर्वाग्मी दृढव्रतः कालनेमि प्रमथनो हरिमर्कटमर्कटः दान्तः शान्तः प्रसन्नात्मा शतकण्ठमदापहृत योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रदष्ट्रो वज्रनखो रुद्रवीर्यसमुद्भवः इन्द्रजित्प्रहितामोघ ब्रह्मास्त्रविनारकः पार्थध्वजाग्रसंवासी शरपञ्जरभेदकः दशबाहुर्लोकपूज्यो जाम्बवत्प्रीतिवर्धनः सीतासमेत श्रीराम भद्रपूजाधुरन्धरः इत्येवं श्रीहनुमतो नाम्नामष्टोत्तरं शतं यः पठेत् शृणुयात् नित्यं सर्वान् कामान् वाप्नुयात्। श्रीहनुमध्यानस्तोत्रम्। नमस्ते देवदेवेश नमस्ते राक्षसान्तक नमस्ते वानराधीश नमस्ते वायुनन्दन नमस्त्रिमूर्तिर्वपुषे वेदवेद्याय ते नमः रेवानदीविहाराय सहस्रभुजधारिणे सहस्रवनितालोल कपिरूपाय ते नमः दशाननवधार्थाय पञ्चाननधराय च सुवरचलाकतत्राय तस्मै हनुमते नमः करकटीवधवेलायां षडाननधराय च सर्वलोकहितार्थाय वायुपुत्राय ते नमः रामाङ्कमुद्राधराय ब्रह्मलोकनिवासिने विंशद्भुजसमेताय तस्मै रुद्रात्मने नमः सर्वस्वतन्त्रदेवाय नानायुधधराय च दिव्यमङ्गलरूपाय हनुमद्ब्रह्मणे नमः दुर्दण्डिबन्धमोक्षाय कालनेमिहराय च मैरावणविनाशाय वज्रदेहाय ते नमः सर्वलोकप्रपूर्णाय भक्तानां हृन्नव्यासिने आर्तानां रक्षणार्थाय वेदवेद्याय ते नमः सर्वमन्त्रस्वरूपाय सृष्टिस्थित्यन्तहेतवे नानावर्णधरायास्तु पापनाशयते नमः गङ्गातीरे विप्रमुख कपिलानुग्रहच्छया चतुर्भुजावताराय भविष्यद्ब्रह्मणे नमः कौपीनकटिसूत्राय दिव्ययज्ञोपवीतिने पीताम्बरधरायास्तु कालरूपाय ते नमः यज्ञकर्त्रे यज्ञभोक्त्रे नानाविद्याविहारिणे त्रिमूर्तितेजो वपुषे दिव्यरूपाय ते नमः कदलीफलहस्ताय हेमरम्बाविहारिणे भक्तध्यानवसन्ताय सर्वभूतात्मने नमः वल्लरीधार्ययुक्ताय सहस्राश्वरथाय च गुण्डक्रियागीतगान चतुराय नमो नमः पञ्चाशद्व्रणरूपाय सूक्ष्मरूपाय विष्णवे
नरवानरवेषाय बहुरूपाय ते नमः लङ्किणीवशवेलाय अष्टादशभुजात्मने ध्वजदत्त प्रपन्नाय अग्निगर्भाय ते नमः उष्ट्रारोहविराराय पार्वतीनन्दनाय च वज्रप्रहारचिह्नाय तस्मै सर्वात्मने नमः पम्पातीरविहाराय केसरीनन्दनाय च तप्तकाञ्चनवर्णाय वीररूपाय ते नमः शक्तिं पाशं च कुन्तं परशमपि हलं तोमरं खेटकं च शङ्खं चक्रं त्रिशूलं मुसलमपि गदां पट्टसमुद्गरं च गाण्डीवं चारुपदमं द्विनवभुजवरे खड्गमय्याददानं वन्देऽहं वायुसूनुं सुररिपुमथनं भक्तरक्षाधुरीणीम्।